ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वादिसन्धिप्रकरणं पठन्तः स्मः। तत्र अस्माकं क्रमे गतपाठे प्रकरणस्यास्य तृतीयः पाठः प्रवृत्तः। तस्मिन् पाठे वयं सर्वादौ तावत् अतोरोरप्लुतादप्लुते इति सूत्रसम्बद्धं विचारमेव तत्र कृतवन्तः। ततश्च तस्मिन्नेव सूत्रे अस्माभिः उदाहरणत्वेन शिवोर्च्यः इति उदाहरणं यत् स्वीकृतं वर्तते, तस्मिन् उदाहरणे तत्र तावत् तन्नाम प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घः यः प्राप्तः तस्य पूर्वसवर्णदीर्घस्य नादिचि इत्यनेन सूत्रेण यः निषेधः अस्माभिः विगतपाठे पठितः उक्तः, तत्र अपवादे निषिद्धे उत्सर्गस्य पुनः उपस्थितिः अथवा स्थितिः न भवति इत्यत्र सूत्रकारस्य तौ सत् भित्योऽध्यौ नदे इति उदाहरणद्वयं नाम सूत्रद्वयं प्रमाणभूतं भवति, अथवा तत्र निर्देशद्वयम् अस्माभिः तत् गृहीतुं शक्यते इति दृष्टं। ततः परं तत्र प्रत्युदाहरणानि दृष्टानि। सूत्रे आदौ तु शिवोर्च्यः इत्यस्य रूपस्य सिद्धिः कृता। आदुगुणः इत्यनेन गुणः एङः पदान्तादति इत्यनेन पूर्वरूपं शिवोर्च्यः इति रूपं साधितम्। ततः परं तत्र सूत्रे अतः इति कुतः उक्तम् इति चेत् तत्र देवा अत्र इति दीर्घात् परस्यापि रोः उत्वं यथा न स्यात् तदर्थम् अतः इत्युक्तम् इति अस्माभिः पठितम्। ततश्च अति इति कुतः उक्तं नाम एङः पदान्ताद् अति इत्यस्मात् अति इत्यस्य अनुवर्तनं कुतः भवति इति चेत् तत्र दीर्घे आकारे परतः अपि रोः उत्वं यथा न स्यात्, अतः श्व आगन्ता इत्यत्र रोः उत्वं न भवति इति। तदनन्तरम् अप्लुतात् इति कुतः उक्तम् इति चेत् सुस्रोता अत्र सनाहि इत्यत्र प्लुतात् परतः विद्यमानस्य रोः उत्वं यथा न स्यात् तदर्थम् अप्लुतात् इत्युक्तम्। ततः च अग्रे तत्र विचारः विहितः यत् प्लुतस्य असिद्धत्वात् अतः परः अयम् अकारः भवति इति। तत्र अप्लुतात् इति विशेषणे तु तत्सामर्थ्यात् न असिद्धत्वं, नाम सूत्रे अप्लुतात् इति विशेषणं यत् प्रदत्तं तद्विशेषणसामर्थ्यादेव तत्र प्लुतस्य असिद्धत्वं न भवति। प्लुतः सिद्धः एव भवति उत्वस्य दृष्टौ। अतः ततः परतः विद्यमानस्य तत्र रोः उत्वस्य वारणाय प्रकृते अस्माभिः तत्र तन्नाम अप्लुतात् इति पदस्य ग्रहणं कर्तव्यमेव। तर्हि तत्र पूर्वपक्षिणा पुनरपि आक्षिप्तं यत् भोः अतीति तपरकरणसामर्थ्यादेव अत्र रोः उत्वं निवृत्तं खलु भवति, अतः कुतः अप्लुतादिति। तर्हि तत्र उक्तं तपरकरणस्य तु प्रकृते सामर्थ्यं न भवति। तपरकरणं तु दीर्घनिवृत्त्या दीर्घस्य नाम दीर्घात् परतः विद्यमानस्य रोः उत्वं न भवतु। अतः तत्र उत्ववारणाय तस्य चारितार्थ्यं वर्तते, प्रकृते तु तस्य सामर्थ्यं नास्ति इति तत्र अस्माभिः व्याख्यायां सिद्धान्तप्रतिपादनपूर्वकं विस्तरेण तत्र प्रतिपादितं। ततश्च तत्र प्रत्युदाहरणान्तरम् अस्माभिः दृष्टम् अप्लुते इति किं तिष्ठदुपयाग्निदत्त इति। नाम अत्र रोः परतः प्लुतः अकारः भवति,
ह्रस्वः अकारः न भवति, अतः एव रोः उत्तुं प्रकृते न भवति। प्रकृते अग्निदत्त इति प्रयोगे तु गुरोरनृतोऽनन्त्यस्याप्यैकीकस्य प्राचाम् इत्यनेन सूत्रेण प्लुतविधानं भवति आद्यस्य अकारस्य इति अपि अस्माभिः पठितं। तदनन्तरम् अस्माभिः सूत्रमारब्धं हसि च इति। तत्र शिवो वन्द्यः इत्यादिषु प्रयोगेषु रोः परतः अप्लुतः अत् न भवति इति कृत्वा अतोरोरप्लुतादप्लुते इत्यनेन सूत्रेण रोः उत्तुं न प्राप्नोति इति कृत्वा अयं सूत्रारम्भः। तस्य च सूत्रस्य अस्माभिः अर्थः दृष्टः इति अप्लुतात् अतः परस्य रोः उः स्यात् हसि इति। अतः तत्र शिवस् वन्द्यः इत्यवस्थायां सकारस्य रुत्वं तस्य उत्वं गुणः शिवो वन्द्यः इति रूपं भवति इति अस्माभिः तत्र दृष्टं। ततश्च तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। तस्य अतपरकत्वाभावात् नाम कस्य रोः इत्यर्थः पूर्वसूत्रेण उत्तुं न प्राप्तमिति वचनमिदं। नाम पूर्वसूत्रेण प्रकृते उत्तुं न प्राप्तं भवति, अतः अस्य वचनस्य आरम्भः अत्र क्रियते इत्यर्थः। एवं खलु। ततः इतः अग्रे अस्माभिः पठनीयं वर्तते। एतावान् विषयः अस्माभिः गते पाठे पठितः अयं च आसीत् तृतीयः पाठः अन्तिमस्य स्वादिसन्धिप्रकरणस्य। नाम अन्तिमं सन्धिप्रकरणम् इदम् अस्माकं वर्तते भवतु। ततः इदानीम् अग्रे पठनीयम्। अग्रे तत्र कश्चन पूर्वपक्षः उपस्थाप्यमानः वर्तते। शिवो वन्द्यः इति रूपम् अस्माभिः साधितमेव। एवञ्च चतुर्थः पाठः अस्य स्वादिसन्धिप्रकरणस्य भवति तत्र आरब्धः। कथयति व्याख्याता, ननु प्रातरत्र भ्रातर्गच्छ इत्यत्र रेफस्य अतोरोरप्लुतादप्लुते इति हसि च इति च उत्वं कुतो न स्यात्। एवं खलु। एकः प्रयोगः अस्ति, प्रातरत्र प्रातर् अत्र, तत्र रेफः वर्तते। तस्य रेफस्य एतेन अतोरोरप्लुतादप्लुते यथा शिवस्वन्द्यः, शिवरुवन्द्यः, शिवर् वन्द्यः, तस्य रोः उत्वं शिव उ वन्द्यः नैव। अत्र शिवस् अर्च्यः इत्यत्र आदौ पश्यन्तु। नाम प्रातरत्र इति प्रयोगस्य शिवोर्च्यः इति प्रयोगेण सह तुलनां कृत्वा पश्यन्तु। ततः परं भ्रातर्गच्छ इत्यत्र शिवो वन्द्यः इत्यनेन प्रयोगेण सह तुलनां कृत्वा पश्यामः। एवं खलु। तर्हि प्रकृते प्रातर् अत्र इत्यत्र प्रातर् इत्यत्र तादृशी एव स्थितिः खलु भवति यथा तत्र शिवर् अर्च्यः एषा स्थितिः आसीत्। तदनन्तरं तस्य अस्माभिः उत्वं कृतं, गुणः कृतः शिवोर्च्यः इति साधितं। तद्वत् प्रातर् अत्र इत्यत्र यः रेफः, तस्य रेफस्य उत्वं गुणः प्रातोत्र इति कुतो नोच्यते। परन्तु प्रातोत्र इति तु प्रयोगः असाधुः। साधुप्रयोगस्तु प्रातरत्र इत्येव। एवमेव भ्रातर्गच्छ, तत्र भ्रातर् गच्छ इत्यवस्थायां भ्रातः इति सम्बोधने भवति। अग्रे वक्ष्यते। भ्रातृ इति ऋकारान्तस्य शब्दस्य सम्बोधने एकवचने च रूपं भवति। तर्हि भ्रातर् गच्छ इत्यत्रापि
रेफात् परतः हश्वर्णः अस्ति एव गकारः, अतः प्रकृतेऽपि उत्वं कुतो न स्यात्। ततः परं गुणादिकं कृत्वा भ्रातो गच्छ इति प्रयोगः कुतः न भवति इति चेत् तत्रैव विचारः क्रियते। पश्यन्तु, पुनः पङ्क्तिं पठन्तु। पूर्वपक्षः सम्यक् बुद्धौ उपस्थापनीयः। ननु प्रातरत्र भ्रातर्गच्छ इत्यत्र रेफस्य अतोरोरप्लुतादप्लुते इति हसि च इति च उत्वं कुतो न स्यात् इत्यत आह। नाम न भवति, अत्र उत्वं न भवति। अनयोः प्रयोगयोः उत्वं न भवति। कुतः न भवति तदुच्यते। किम्? रोरित्यनुकाराबन्धग्रहणान्नेह इति अस्यां पङ्क्तौ समाधानं वर्तते। अतः अस्याः पङ्क्तेः सम्यक्तया तत्र विग्रहः ज्ञातव्यः। रोः नाम अतोरोरप्लुतादप्लुते इत्यत्र रोः इति खलु उक्तं। यस्य च अनुवर्तनं हसि च इत्यत्र अपि भवति। तत्र उकारानुबन्धग्रहणं कृतम् एवं खलु। नाम उकारस्य अनुबन्धग्रहणं, नाम उकारः तत्र इति संज्ञकः योजितः एवं किल। तद् अनुबन्धग्रहणात् नेह नाम अत्र न, नाम अस्मिन् प्रयोगे न इति तद् कथयति व्याख्यातः। पश्यन्तु, उकारः अनुबन्धः अर्थात् इत् संज्ञकः। अनुबन्धो नाम इत् संज्ञकः। यस्य सः उकारानुबन्धः इति। कस्य? रेफस्य इत्यर्थः। अतः अग्रे कथयति, तस्यैव उत्वविधौ ग्रहणात् प्रातरत्र भ्रातर्गच्छ इत्यत्र रेफस्य उत्वं न भवति इति। एवं खलु। नाम यत्र रोः सकाशात् लब्धः रेफः, नाम रु इत्यस्य अनुबन्धलोपं विधाय यः रेफः लब्धः भवति तस्य एव उत्वम्, अथवा रोः एव उत्वम्। यः तु रोः सकाशात् लब्धः रेफः नास्ति तस्य उत्वं तु न भवति इत्यसौ विषयः कथं ज्ञायते? अयं विषयः तत्र अतोरोरप्लुतादप्लुते इत्यत्र रोः इति यदुक्तं तद्बलात् ज्ञायते। नाम तत्र रेफस्य उत्वं भवतु इति नोक्तं वर्तते। तत्र रोः उत्वं भवतु इत्युक्तं वर्तते। यद्यपि सत्यं रु इत्यस्यापि तत्र ऋ इत्येव अवशिष्यते, तत्सर्वम् अङ्गीकुर्मः। परन्तु यदि केवलस्य रेफस्यापि नाम सर्वविधस्यापि यदि रेफस्य उत्वं विवक्षितं स्यात् तदा अतोरोरप्लुतादप्लुते इत्यत्र अतोरोः इति न कथयति स्म। एवं खलु। तत्र अतोरोप्लुतादप्लुते इति कथयति स्म। अर्थात् अतः परस्य रः अथवा रस्य इति कथयति स्म, रोः इति न कथयति स्म। रु र अनयोः अस्ति कश्चन भेदः। अतः अतोरोरप्लुतादप्लुते इत्यत्र रोः इति यदुक्तं नाम उकारानुबन्धसहितस्य रेफस्य उत्वं भवतु इति यदुक्तं तेन विषयः एषः स्पष्टः भवति यत् यत्र रोः सकाशात् रेफः न लब्धः वर्तते, नाम तस्य उकारः अनुबन्धः नास्ति, तत्र तस्य उत्वं न भवति इति। प्रकृते उभयत्रापि तथैव अस्ति। प्रातरत्र भ्रातर्गच्छ
अत्र रोः सकाशात् न लभ्यते रेफः। यथा शिवर अर्च्य, शिवर वन्द्यः, तत्र विद्यमानः रेफः रुः। प्रकृते प्रकृते प्रयोगद्वये विद्यमानः रेफः र एव, अयं न रुः। एवं खलु। अतः प्रकृते अस्य उत्पन्न भवति इति। तर्हि अनयोः द्वयोः प्रयोगयोः, कयोः प्रयोगयोः, प्रातर्गच्छ, प्रातरत्र, प्रातर्गच्छ इत्यत्र कथं ज्ञायेत यत् प्रकृते विद्यमानः रेफः रोः सकाशात् न लब्धः वर्तते वा न वा इति चेत् तज्ज्ञानार्थम् अस्माभिः अनयोः द्वयोः शब्दयोः प्रातर् भ्रातर् किञ्चित् एतेषां रूपसिद्धिविषये वा अथवा अत्र किं प्रातिपदिकं वर्तते, कः प्रत्ययः भवति इति एतद्विषये अस्माभिः सामान्येन यदि ज्ञायते पर्याप्तं भवति, विषयः स्पष्टः भवति यत् प्रकृते कुतः रुः नास्ति, कुतः ऋ इत्येव अस्ति। एवं खलु। अतः तदग्रे कथयति प्रातर् इति हि रेफान्तम् अव्ययम्। इदम् एकम् अव्ययं वर्तते, अत्र मूलशब्दः एव रेफान्तः वर्तते प्रातर् इति। कथयति न तत्र रेफः उकारानुबन्धवान्। प्रकृते प्रातशब्दात् प्रात इति कश्चन शब्दः वर्तते, तस्मात् सुप्रत्ययः कृतः, तस्य ऋत्वं कृतं, तस्य रोः अयं ऋ इति वर्तते इति नास्ति। अयं तु स्वाभाव्येन एव मूलतः एव शब्दः प्रातर् इति रेफवान् वर्तते। प्रातर् इति केवलः रेफः एव तत्र वर्तते, तस्य उकारः इति संज्ञकः नास्ति। एवं खलु। अतः एव तत्र तु रोः उत्वं भवतु इत्युक्तं वर्तते, अतोरोरप्लुतादप्लुते इत्यत्र हसि च इत्यत्र च, वा न वा। परन्तु प्रकृते तु रुः नास्ति, प्रकृते तु केवलः ऋ अस्ति। अस्माकं कृते तु तादृशः ऋ अपेक्षितः यस्य उकारः इति संज्ञकः भवेत्। अतः प्रकृते तस्य उत्वं न भवति। अग्रे कथयति भ्रातृशब्दात् सम्बुद्धिः सुः इति। भ्रातृ इति शब्दः, तस्मात् सम्बुद्धिसंज्ञकः प्रत्ययः, सम्बुद्धि नाम सम्बोधने सुप्रत्ययः भवति। का स्थितिः जायते? भ्रातृ सु, भ्रातृ इति ऋकारान्तः शब्दः। ततः परं ऋतोऽङि सर्वनामस्थानयोः इति ऋकारस्य गुणः अकारोरपरः। नाम तेन तत् सूत्रम् अस्माभिः शब्दाधिकारे अग्रे पठिष्यते। तेन सूत्रेण ऋकारस्य गुणः भवति। भ्रातृ सु इत्यवस्थायां ऋकारस्य गुणः अ इति भवति, स च रपरः सन् भवति। तदेव अतः एव उक्तवान् गुणः अकारोरपरः। अतः ऋ इत्यस्य वर्णस्य स्थाने अर् इति आयाति। अतः भ्रात् अर्, भ्रातर् सु। प्रकृते यः सुप्रत्ययः तस्य अग्रे कथयति हल्ङ्यादिना सुलोपः, नाम हल्ङ्याभ्यो दीर्घात् सुतिस्वृक्तं हल् इति अग्रे यत् सूत्रं वर्तते, तेन सूत्रेण अत्र विद्यमानस्य सोः लोपः भवति। एवं खलु। अतः प्रकृते भ्रातर् इति अवशिष्यते, तस्य रेफस्य विसर्गः भवति, भ्रातः इति लभ्यते। तत्र कथयति अत्रापि न रेफः उकारानुबन्धवान्, नाम प्रकृते यः रेफः वर्तते सः अपि उकारानुबन्धवान् नास्ति। अयं तु ऋवर्णस्य स्थाने गुणः कृतः, तदनन्तरं स च गुणः रपरः सन् प्रवृत्तः, तदनन्तरम् अयं लब्धः वर्तते रेफः। एवं खलु। नाम प्रकृते तस्य
उकारः इति संज्ञकः नास्ति इति कृत्वा अस्यापि उत्वं न भवति। अत एव कथयति अग्रे, अतः उभयत्रापि, उभयत्र नाम प्रातरत्र इत्यत्र भ्रातर्गच्छ इत्यत्र च रेफस्य उत्वं न भवति इत्यर्थः। एवं खलु। अतः प्रयोगसमये अस्माभिः नाम उत्वं यदि वयं कर्तुकामाः भवामः तर्हि सम्यक्तया बुद्धौ विनिश्चित्य समालोड्य यत् प्रकृते रोः एव एषः रेफः वा अथवा रुभिन्नः रेफः वा इति अवश्यम् आलोचनीयम्। ततः अग्रे कथयति, अथ देवा इह इति रूपं दर्शयितुमाह। देवास् इह इति स्थिते रुत्वम् इति मूले पश्यन्तु, देवास इह। तत्रापि तत्र नाम एतस्य रूपस्य सिद्धिः कर्तव्या वर्तते। वयं जानीमः देवास् इति स्थितिः क्व भवति, प्रथमाविभक्तेः बहुवचने भवति। देवशब्दात् देव इति अकारान्तात् जस् प्रत्ययः भवति, तस्य अस् इति अवशिष्यते। देव अस् प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घो भवति। देवास् इति प्रयोगस्तु साधनीयः वर्तते। देवा इह इति सन्धियुक्तः प्रयोगः। अतः तत्र देवास् इह इत्यवस्थायाम् अग्रे कथयति रुत्वं केन, ससजुषोरुः। इदानीं भवद्भिः इदमपि अवगम्यमानं स्यात् यत् ससजुषोः इत्यनेन रुः कुतः उच्यते, तत्र उकारस्य इतसंज्ञा कुतः उच्यमाना वर्तते इत्येतत् सर्वमपि विचिन्त्य सूत्रकारेण अतीव सूक्ष्मबुद्ध्या सूक्ष्मेक्षिकया सर्वमपि सूत्रजालं निर्मितं वर्तते। रु इत्यत्र उकारस्य अनुबन्धस्य अपेक्षा वर्तते अतोरोरप्लुतादप्लुते इत्यत्र। तत्र कुतः अपेक्षा वर्तते, यत् रुभिन्नस्यापि उत्वं यथा न स्यात् एतदर्थम्। अतः सर्वमपि सुव्यवस्थितं सूत्रजालम् इदं भवति अस्माकं सूत्रकारस्य। भवतु। आम्, तर्हि रुत्वं विहितं। का स्थितिः लब्धा, देवा रु इह, अनुबन्धलोपः नाम अनुबन्धसंज्ञकः सः देवार् इह, नाम प्रकृते अयं रेफः उकारानुबन्धवान् वर्तते। समीचीनम्। आम्, ततः प्रकृतस्थितौ तत्र सूत्रम् आरभ्यते। हसि च पश्यन्तु, 1400 सूत्रं भवति। इदं तत्रैव सूत्रद्वयात् अग्रे यदि वयं पश्यामः तत्रैव पादे तत्र अग्रिमं सूत्रं भवति, तदस्माभिः अधुना पठ्यते। सूत्रं भवति एवं, भो भगो अघो पूर्वस्य योषी इति। सर्वादौ सूत्रस्य तत्र पदच्छेदः द्रष्टव्यः। तत्र सूत्रे प्रथमं पदं भवति भो भगो अघो अपूर्वस्य इति। एवं किल। षष्ठीविभक्तेः एकवचनम् अस्ति, विग्रहस्तु कर्तव्यः वर्तते। ततश्च यः द्वितीयं पदं वर्तते। यः सत्यं, प्रथमाविभक्तेः एकवचनं भवति तत्र। अशि, अशि इत्यत्र सप्तमी विभक्तेः एकवचनं भवति। योषि इति भवन्तः अत्र सन्धिकार्यं सद्यः एव पठितं। क्व इति चेत्
शिवोर्च्यः, शिवस् अर्च्यः इत्यत्र यथा शिवोर्च्यः इति साधितं तद्वद् प्रकृते यस् अर्च्यः ऋत्वं, यरु अर्च्यः, यर अर्च्यः, एवं खलु उत्वं य उ अर्च्यः गुणः, यो अर्च्यः एङ्गः पदान्तादत् इत्यनेन पूर्वरूपं क्षन्तव्यः सो अर्च्यः न अशि अस्ति अत्र, यो अशि योषि इति रूपं यथा नाम यत् सन्धिकार्यम् अस्माभिः पठितं तस्य प्रकृते अस्माभिः नाम विनियोगः अपि कर्तव्यः, नाम तस्य सन्धिकार्यस्य प्रकृते प्रयोगः कर्तव्यः। आम्, अष्टाध्याय्याम् इदं सूत्रं हसि च इत्यत्र नास्ति, हसि च अतोरोरप्लुतादप्लुते हसि च इति तु भिन्नम्, इति तु षष्ठाध्याये, इदं तु अष्टमाध्याये वयं स्मः। अष्टमाध्यायस्य तृतीयपादस्य सप्तदशम् इदं सूत्रं भवति। अतः पूर्वं मया अविचिन्त्य या संख्या उक्ता अथवा क्रमः उक्तः सः परिष्करणीयः भवतु। नाम प्रकृते विग्रहं पश्यामः, यद्यपि अग्रे वक्ष्यते तद्विषये अपि विचारः करिष्यते, परन्तु तत् भो भगो अघो अपूर्वस्य इत्यस्य विग्रहं पश्यामः। भोश्च भगोश्च अघोश्च अथवा भोश्च भगोश्च अघोश्च अपूर्वश्च, भो भगो अघो अपूर्वं समाहार द्वन्द्वः प्रकृते भवति। भो भगो अघो अपूर्वस्य षष्ठीविभक्तेः एकवचनं भवति। सम्यक्। अत्र अपूर्वस्य इत्यत्रापि विग्रहः वक्ष्यते। अह पूर्वः यस्मात् सः अपूर्वः, तस्य अपूर्वस्य, एवं रीत्या। अतः एवं सामान्येन विग्रहः अधुना दृष्टः, विशेषेण तु अग्रे चर्चा भविष्यति। एवं खलु। अथवा एवमपि वक्तुं शक्यते, भोश्च भगोश्च अघोश्च अश्च, भो भगो अघो आह, अत्र विलक्षणः कश्चन विग्रहः अस्ति। भो भगो अघो आह इतरेतर योगद्वन्द्वः अपि वक्तुं शक्यते। अस्तु, पुनः अवधानेन शृण्वन्तु। भोश्च भगोश्च अघोश्च अश्च, भो भगो अघो आह इतरेतर योगद्वन्द्वः। अग्रे अधुना बहुव्रीहिः वक्तव्यः। भो भगो अघो आह पूर्वाः यस्य सः भो भगो अघो अपूर्वः, तस्य भो भगो अघो अपूर्वस्य, एवं खलु। यः अशि प्रकृते किं किम् अनुवर्तते, अतोरोरप्लुतादप्लुते इत्यस्मात् रोः इति अनुवर्तते, एवं खलु। ततश्च संहितायाम् इत्यस्य अधिकारस्तु वर्तते एव। प्रकृते भो भगो अघो अपूर्वस्य इति कस्य विशेषणं वर्तते, यद् अनुवृत्तं वर्तते रोः इति पदं, तस्य विशेषणं वर्तते। नाम भो भगो अघो अपूर्वः यः रुः, तस्य यः अर्थात् यकारादेशः भवति कदा, यदा तस्मात् परतः तत्र अश्प्रत्याहारस्थः वर्णः भवति इति उच्यते, एवं खलु। इति सामान्येन पदच्छेदं विधाय तस्य सूत्रार्थः सामान्येन अस्माभिः दृष्टः, एवं खलु। इदानीं व्याख्यातारं पश्यामः किं कथयति। रोस्सुपि इत्यतः पूर्वम् अष्टाध्याय्यां
भवति रोः सुपि इति सूत्रं तस्मात् रोः इति अनुवर्तते। अतः तदपि कुर्वन्तु। मया प्रमादवशात् पूर्वं यदुक्तम् अतोरोरप्लुताद् प्लुते इत्यतः रोः इति अनुवर्तते नैव। सः तु षष्ठः अध्यायः, तस्य सम्बन्धः अत्र नास्ति। रोः सुपि इति यत् साक्षात् पूर्वं सूत्रं पठितं भो भगो अघो इति, तस्मात् रोः इति अत्र लभ्यते। भवतु अग्रे कथयति भो भगो अघो एतेषां द्वन्द्वः इत्येषां द्वन्द्वः नाम एतेषां प्रकृते द्वन्द्वो भवति इत्यर्थः। एवं खलु। अग्रे उच्यते एते पूर्वे यस्मात् इति बहुव्रीहिः। नाम एते यस्मात् पूर्वे भवतः, पूर्वाः इति पूर्वं मया उक्तं, पूर्वे भवतः इत्यपि वक्तुं शक्यते। पूर्वशब्दस्य विकल्पेन सर्वनामसंज्ञा भवति, भवतु नाम पूर्वशब्दश्च प्रत्येकं सम्बध्यते। एवं खलु। द्वन्द्वादौ द्वन्द्वान्ते द्वन्द्वमध्ये च श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति खलु वयं वदामः। कश्चन न्यायः अग्रे इतोपि स्पष्टः भविष्यति। सः न्यायः प्रकृते अपूर्वस्य नाम भो भगो अघो अपूर्वस्य इत्यत्र पूर्वशब्दः सर्वान्ते यः श्रूयते तस्य प्रत्येकं पदेन सह सम्बन्धः भो इत्यनेनापि भगो इत्यनेन सह अपि अघो इत्यनेन सह अपि अ इत्यनेन सह अपि सम्बन्धः भवति। एवं खलु। ततः कथयति भो पूर्वकस्य नाम तस्य सर्वैः सह सम्बन्धः वर्तते इति कृत्वा भो पूर्वकस्य भगो पूर्वकस्य अघो पूर्वकस्य अकारपूर्वकस्य च रोः इति अर्थः एतावता लब्धः भवति। एवं खलु। तदाह एतत्पूर्वकस्य नाम तत्र एतत् शब्देन किं ग्राह्यं सूत्रे भो भगो अघो अ इति एतावान्यः विषयः उक्तः, सः विषयः पूर्वं भवति यस्मात् कस्मात् रोः। तादृशस्य रोः यत्त्वं नाम यकारादेशः भवति। नाम यदि रु एतस्मात् पूर्वं भोस् इति भवति अथवा भगोस् इति भवति कश्चन शब्दः, अथवा अघोस् इति भवति, अथवा अकारः ततः पूर्वं भवति। अपि च अत्र केवलः अकारः गृहीतः, तत्र तपरकरणं नास्ति इत्यपि अस्माभिः अवधानं कर्तव्यं। कुतः? यतः प्रकृते दीर्घोऽपि अकारः ग्राह्यः वर्तते। अतः समीचीनं। तद् उदाहरणे स्फुटीभविष्यत्येव। अतः तादृशस्य रोः स्थाने यकारादेशः भवति। य इति सूत्रे अकारः उच्चारणार्थः भवति। व्यञ्जनभूतः एव यकारः तत्र इष्टः वर्तते। एवं खलु। ततः कदा भवति ततः परतः, तस्मात् रोः परतः अश्प्रत्याहारस्थः अपि कश्चन वर्णः अपेक्षितः भवति। तदैव भवति। समीचीनम्। इदानीम् अग्रे कथयति व्याख्याता अत्र सूत्रे भगो अघो इत्यत्र अघो पूर्वस्य इत्यत्र च एङ् पदान्तादति इति पूर्वरूपम् आशङ्क्याः। नाम प्रकृतिसन्धिकार्यं स्यात् खलु, कथमेवं सूत्रकारेण प्रयोगः क्रियते वा न वा? यथा भगो अघो सूत्रे पश्यन्तु, भगो अघो इत्यत्र एङ् पदान्तादति इत्यनेन पूर्वरूपं स्यात्। भगो घो इति वक्तव्यं। यथा देवो अर्च्यः देवोऽर्च्यः तद्वत् प्रकृतेऽपि भगो अघो पूर्वरूपे सति भगो घो इति वक्तव्यम्। अपि च कथयति अघो अपूर्वस्य इत्यत्र च
तत्रापि पूर्वरूपं स्यात् खलु। अघो अपूर्वस्य, अघो पूर्वस्य इति वक्तव्यम्। अतः सूत्रं वस्तुतः कथं वक्तव्यं, सन्धिकार्यं विधाय इत्थं वक्तव्यं। कथं? भो भो भगो घो पूर्वस्य। परन्तु तथा न उक्तं, सन्धिकार्यं न विहितं। भो भगो अघो अपूर्वस्य इति सन्धिकार्यं विनैव समस्तपदेऽपि पदानां पाठः कृतः। तथा तु न भवति। संहिता नित्या भवति समासे। एवं खलु। संहितैकपदे नित्या, नित्या धातुपसर्गयोः, नित्या समासे वाक्ये तु सा विवक्षामपेक्षते इति खलु वदामः। तर्हि यत्र च संहिता नित्या तत्र सन्धिकार्यमपि नित्यं। तर्हि प्रकृते समस्तपदं वर्तते, समासः वर्तते। अतः कुतः सूत्रकारेण प्रकृते सन्धयः न कृताः, नाम सन्धिकार्यद्वयम् अत्र यत् कर्तव्यं तन्न कृतं। कुतः न कृतं तदेव कथयति। एङः पदान्तादतिति पूर्वरूपमाशङ्क्याः असन्धिरिति मूले पश्यन्तु। असन्धिः सौत्रः इति। असन्धिः नाम सन्धेः अभावः, तदेव अग्रे कथयति। सन्ध्यभावः सूत्रप्रयुक्त इत्यर्थः। नाम प्रकृते सन्धेः अभावः आर्षत्वात् ऋषिणा आचरितः वर्तते। स्पष्टतार्थं, स्पष्टप्रतिपत्त्यर्थं, स्पष्टतया अवगमनं भवतु पठितॄणां, तदर्थं प्रकृते सन्धेः अभावः आश्रितः। एवं खलु। सौत्रत्वात् नाम तत्र ऋषिः समर्थः। वेदे एतादृश्यः व्यवस्थाः दृश्यन्ते। क्वचित् सन्धिकार्यं सत्सु निमित्तेष्वपि न दृश्यते। कुतः? तर्हि तत्र वेदत्वात् अथवा छान्दसत्वात् साधुत्वम् इति कथयामः। तावत् सामर्थ्यं ऋषेः अपि भवति, मुनेः अपि भवति, यत् सः स्वशिष्येभ्यः स्पष्टप्रतिपत्त्यर्थं क्वचित् सन्धेः अभावम् आचरति। तदेव अत्र प्रकृते कृतं वर्तते। अतः किमुक्तं? सन्ध्यभावः सूत्रप्रयुक्तः इत्यर्थः। नाम सौत्रत्वात् अस्य सन्धेः अभावस्य साधुत्वम् अस्माभिः मन्तव्यम्। वस्तुतः समासे सन्धिः तु कर्तव्यः एव। अस्मदादिभिः तु तथा कर्तुं नैव शक्यते। असाधुत्वं तत्र भवति। भवतु नाम अग्रे कथयति। कृतलब्ध इत्यण् नाम कृतलब्धक्रीतकुशलाः इति एकं सूत्रं तद्धितेषु पठिष्यते। तेन सूत्रेण अणप्रत्ययः वर्तते। क्व? सौत्रः इत्यस्मिन् शब्दे। तदर्थं कथयन्नस्ति एषः। सूत्रे कृतम् इत्यस्मिन् अर्थे, स च अर्थविशेषः तद्धितेषु पठिष्यते इत्युक्तमेव। सूत्रे कृतम् इत्यस्मिन् अर्थे सूत्र इति शब्दात् अणप्रत्ययः सूत्र अण् अणित् भवति इति कृत्वा तद्धितेषु च आमादेः इत्यनेन आदिवृत्तिः भवति। सौत्र अ भत्वात् अकारलोपः, अर्थात् त्र इत्यत्र विद्यमानः यः अकारः तस्य लोपः। सौत्र सौत्र असन्धिः इत्यस्य विशेषणं तद्भवति। अतः सौत्रः इति पुल्लिङ्गतः तत्र दृश्यते। विशेषेण तु इदं सूत्रं कृतलब्धक्रीतकुशलाः अस्माभिः अग्रे पठिष्यते। अतः तत्र एवं रीत्या विवेकः कर्तव्यः। ततः परं तत्र एतावदुक्त्वा अग्रे कथयति। किं कथयति चेत् देवाय इह इति स्थिते यलोपं स्मारयति इति। आम्, तर्हि एतावता देवाय इह इति स्थितिः कथम् आगता? नाम देवास् इह इति खलु स्थितिः, तस्य ऋत्वम् इति मूले उक्तमेव।
एवं खलु। अतः देवा रु इह, प्रकृतेरोः परतः अश् प्रत्याहारस्थः वर्णः अस्ति एव। अतः देवा य इह, नाम नाम एतस्य रोः स्थाने भो भगो अघो अपूर्वस्य, प्रकृते विद्यमानात् रोः पूर्वं भोस् नास्ति, भगोस् नास्ति, अघोस् अपि नास्ति, परन्तु अकारः तु अस्ति। स च अकारः वकारोत्तरवर्ती आकारः, यतः अकारेण दीर्घस्यापि तत्र ग्रहणं भविष्यति। अतः अत्र यत्वं का स्थितिः जाता, देवाय इह, देवाय इह इत्यवस्थायां पूर्वं पठितं यलोपं स्मारयति इति कथयति व्याख्याता। लोपशाकल्यस्येति तच्च सूत्रं पूर्वं पठितम् अस्माभिः, एवं खलु। अवर्णपूर्वयोः यवयोः तत्र लोपः स्यात् अशि परतः इति खलु तत्र पठितम्। अतः प्रकृते लोपशाकल्यस्य इत्यनेन पक्षे, नाम विकल्पेन, नाम शाकल्यमते लोपः भवति इति अतः कथयति देवा इह इति यलोपपक्षे रूपं, नाम यलोपः यस्मिन् पक्षे भवति तस्मिन् पक्षे इदं रूपम् इति। अग्रे कथयति तदभावे देवायिहेति मूले उक्तमेव खलु, नाम यस्मिन् पक्षे यकारस्य लोपः न भवति तस्मिन् पक्षे तत्र सः यकारः तथैव तिष्ठति। अतः देवाय इह देवायिह इति तत्र रूपं भवति इत्यर्थः। एवं खलु। ततः प्रत्युदाहरणम् अत्र प्रस्तूयते अग्रे, दलप्रयोजनम्, एवं खलु। पृच्छति अशि किम्, नाम अशि मूले पश्यन्तु, अशि किं नाम अशि इति कुतः इति चेत् देवारु सन्ति इत्यत्र तदेव कथयति व्याख्याता एव, देवास् सन्ति इति स्थिते सस्य रुः, नाम देवास् इत्यत्र यः सकारः वर्तते तस्य ऋत्वं भवति, एवं खलु। देवारु सन्ति ऋत्वं केन, ससजुषोरुः इत्यनेन तत्र कथयति तस्य अशपरकत्वाभावात् यत्वन्न, एवं खलु। अस्मात् रोः परतः कः वर्णः वर्तते, सन्ति इत्यस्य सकारः, सः किम् अश्प्रत्याहारे अन्तर्भवति वा इति चेत् न, अश्प्रत्याहारे तस्य अन्तर्भावः एव नास्ति, अतः यत्वमपि न भवति। कथयति किन्तु विसर्गः केन, खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गः, का स्थितिः, देवाः सन्ति, तदनन्तरं विसर्जनीयस्य सः इति यत् सूत्रं पूर्वं पठितं तेन सूत्रेण विसर्जनीयस्य स्थाने सकारादेशः भवति। देवास् सन्ति मेलनेन देवास् सन्ति इति रूपं भवति। अतः प्रकृते अश्भिन्ने वर्णे परतः अपि रु इत्यस्य स्थाने यकारादेशः यथा न स्यात्, तदर्थम् अश्ग्रहणं सूत्रे कृतं वर्तते, भो भगो अघो अपूर्वस्य योषि इत्यत्र। समीचीनम्। तत्र पुनः अग्रे उच्यते, नाम मूले एतत् प्रत्युदाहरणसन्दर्भः, नाम एतावता, नाम अश्ग्रहणं कुतः इति सामान्येन यदुक्तं देवाः सन्ति एतावता उक्तः विषयः सम्पन्नः भवति, परन्तु एतत् प्रत्युदाहरणसम्बद्धः विशिष्टः अत्र अग्रे विचारः अस्माभिः कर्तव्यः वर्तते, एवं खलु। तद् अवधानेन तत्र श्रोतव्यम्। तत्र पूर्वपक्षः उपस्थाप्यते आदौ, समीचीनम्।
कथयति नन्वेह अशग्रहणं व्यर्थम्। अशग्रहणस्य प्रयोजनं नास्ति इति पूर्वपक्षी कथयन् अस्ति, प्रतिपादयन् च वर्तते। कुतः अग्रे कथयति न च देवार सन्ति इति स्थिते रेफस्य यत्त्वव्यावृत्त्यर्थं तदिति वाच्यं। नाम एतावता भवद्भिः एवमेव खलु उक्तं, देवार सन्ति इत्यत्र रेफः यः वर्तते उकारानुबन्धवान्, तस्य यत्त्वं न भवतु, तस्य स्थाने प्राप्यमाणस्य यत्त्वस्य व्यावृत्तिः भवतु, अर्थात् निवृत्तिः भवतु। तदर्थं तद् नाम तदर्थं तत्र रेफः पठ्यते, तदर्थं तत्र अशि इति ग्रहणं क्रियते इति यदुक्तम् इति न च वाच्यम् इति एवं रीत्या न वक्तव्यम् इति। कुतः इति चेत् अग्रे उच्यते यत्त्वस्य असिद्धतया विसर्गे सति। नाम यत् प्रयोजनं भवद्भिः उक्तं तत् प्रयोजनम् अत्र न वक्तव्यम् इति। यत्त्वस्य अत्र निवृत्तिः प्रकारान्तरेणापि भवति, अशि इति पदस्य ग्रहणं कर्तव्यमेव इति नास्ति। तत्र कथयति यत्त्वस्य असिद्धतया। एवं खलु यत्त्वं केन उच्यते, तत्र भो भगो अगो अपूर्वस्य योषि इत्यनेन खलु उच्यते। विसर्गे सति विसर्गत्वं केन उच्यते, खरवसानयोर्विसर्जनीयः इत्यनेन उच्यते। द्वयोः अपि सूत्रयोः अष्टाध्याय्यां क्व स्थितिः वर्तते इति चेत् अत्र अस्मिन्नेव पादे खरवसानयोर्विसर्जनीयः इति 15 सूत्रं भवति। ततः रोस्सुपि तदनन्तरं भो भगो अगो अपूर्वस्य योषि इति 17 सूत्रं भवति। एवं खलु। अतः तदेव कथयति यत्त्वस्य असिद्धतया, नाम विसर्गे कर्तव्ये यत्त्वम् असिद्धं भवति। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वम्। एवं खलु। तत्र कथयति यत्त्वस्य असिद्धतया विसर्गे सति, नाम यत्त्वं तत्र असिद्धं भवति, विसर्गः एव तत्र तिष्ठति। सत्त्वे नाम विसर्जनीयस्य सः इत्यनेन विसर्गस्य स्थाने सत्त्वे देवाः सन्ति इति सिद्धेः इति शङ्कते। नाम देवाः सन्ति इति प्रयोगः एवं रीत्या सिद्ध्यत्येव खलु। एवं खलु। अतः एतादृशं पूर्वपक्षिणः विषयं श्रुत्वा अथवा एतादृशं पूर्वपक्षं बुद्धौ संस्थाप्य प्रकृते शङ्कते, नाम शङ्कां करोति मूले। कथं पश्यन्तु। यद्यपि इति मूले पश्यन्तु। यद्यपि इह नाम अस्मिन् प्रयोगे यत्त्वस्य असिद्धत्वात् विसर्गो लभ्यते। एवं खलु। नाम यत्त्वस्य असिद्धत्वं वर्तते, विसर्गे कर्तव्ये यत्त्वस्य असिद्धत्वं वा न वा, पूर्वत्रासिद्धम् इत्यनेन। तर्हि यत्त्वं तत्र न सम्पन्नम् एव वर्तते, तत्र तु रुः तथैव अस्ति। अतः खरवसानयोर्विसर्जनीयः इति दृष्टौ तत्र यत्त्वमेव नास्ति, अतः तस्य रेफस्य विसर्गः क्रियते। नाम विसर्गः लभ्यते, सत्यं। तदेव व्याख्यातारमपि अनुसरन्तु। तत्र कथयति अस्तु यत्त्वस्य असिद्धत्वात् रेफस्य विसर्गः। शङ्का उपस्थाप्यमाना अस्ति तावदेव, अयमेव सिद्धान्तः इति न। अशि इति ग्रहणम् अपेक्षितमेव, तद्व्यर्थं नास्ति। नाम अस्तु यत्त्वस्य असिद्धत्वात् रेफस्य विसर्गः, नाम यद्यपि यत्त्वस्य असिद्धत्वात् विसर्गः लभ्यते, अस्तु तथा भवतु। नाम कथयति तथापि, मूले कथयति तथापि विसर्गस्य
मूले पश्यन्तु। तथापि विसर्गस्य स्थानिवद्भावेन ऋत्वाद्यत्वं स्यात् उच्यते। तथापि तस्य स्थानिवद्भावेन ऋत्वाद् यत्वं दुर्वारं। नाम तस्य कस्य विसर्गस्य। विसर्गः कस्य स्थाने क्रियते? रेफस्य स्थाने क्रियते। रेफः कः? रेफः रुः, उकारानुबन्धवान्। अतः आदेशः स्थानिवत् स्यात्। एवं खलु? तर्हि प्रकृते आदेशः कः? आदेशः विसर्गः, स्थानिः कः? रुः, अर्थात् रोः यः रेफः अस्ति सः। अतः आदेशः अर्थात् विसर्गः स्थानिवत् स्यात् अर्थात् रुवत् स्यात्। तस्मिन् ऋत्वम् अतिदिष्टं स्यात् स्थानिवद्भावेन। ऋत्वं यदि अतिदिष्टम् अस्मिन् विसर्गे तदा तु यत्वं सावकाशं खलु। विसर्गः भवतु नाम, परन्तु स्थानिवद्भावेन अस्मिन् विसर्गे ऋत्वातिदेशः। विसर्गे ऋत्वं यदि सङ्क्रान्तम् अथवा अतिदिष्टं तर्हि भोभगोपूर्वस्य इत्यस्य तत्र प्राप्तिः भविष्यत्येव, यत्त्वं भविष्यत्येव। तच्च दुर्वारम् अर्थात् वारयितुं न शक्यते, तस्य निवारणं कर्तुं न शक्यते। तस्य निवृत्तिः भवतु एतदर्थमेव तत्र नाम स्थानिवद्भावेन प्राप्तस्य यत्त्वस्य निवृत्तिः भवतु एतदर्थं तत्र अशग्रहणम् आवश्यकं। तदेव कथयति अग्रे। अतः अशग्रहणम् आवश्यकम् इति भावः। एतदर्थं तत्र अतीव विचिन्त्य सूत्रे भोभगोगो अपूर्वस्य योषि इत्यस्मिन् सूत्रे अशि इति पदस्य ग्रहणं कृतं यद् वर्तते तस्य अपेक्षा वर्तत एव इति उच्यते। एवं खलु? अग्रे उच्यते इतोपि व्याख्या नाम पूर्वपक्षी सन्तुष्टः नास्ति। तेन पुनः अग्रे उच्यते किं पश्यन्तु। ननु यत्त्वविधौ विसर्गस्य स्थानिवद्भावेन कथं ऋत्वम् इति। एवं किल? नाम यत्त्वविधौ कर्तव्ये विसर्गस्य स्थानिवद्भावेन ऋत्वं कथं? सः शङ्कते अथवा कथयति अनल्विधौ इति निषेधात्। आदेशः स्थानिवत् स्यात् परन्तु न अल्विधौ। एवं खलु? न तु स्थान्यलाश्रयविधौ इति तत्र अस्माभिः विस्तरेण पठितं। स्थानिवदादेशो नल्विधौ इति सूत्रप्रपञ्चनवेलायाम्। एवं खलु? तर्हि प्रकृते कथं स्थानिवद्भावेन भवद्भिः तत्र विसर्गे ऋत्वधर्मारोपः क्रियते? कथयति अग्रे विसर्गस्थानीभूतं रेफमाश्रित्य। एवं किल? विसर्गस्थानीभूतं रेफम् आश्रित्य नाम विसर्गस्य स्थानी कः? रेफः। रेफस्य स्थाने खलु विसर्गः क्रियते। तर्हि स्थानी रेफः, आदेशः विसर्गः। तर्हि तादृशं तादृशः विसर्गस्थानीभूतः यः रेफः तं रेफम् आश्रित्य प्रवर्तमानस्य यत्त्वविधेः स्थान्यलाश्रयत्वात्। एवं खलु? नाम अस्य यत्त्वविधेः नाम स्थानीभूतः यः अल् एकः अल् तदाश्रयत्वं प्रकृते विद्यमानस्य यत्त्वविधेः वर्तते। तत्र तु स्थानिवद्भावः न भवति इति अनल्विधौ इति तत्र निषेधः उक्तः वर्तते। अतः एव न तु स्थान्यलाश्रयविधौ इति तत्र सूत्रार्थः उपपन्नः भवति। तस्य च अस्माभिः शुद्ध्युपास्यः इति साधनवेलायां विस्तरेण तत्र विचारः कृतः वर्तते। तद्वत् प्रकृतेपि कथं वा स्थानिवद्भावेन विसर्गे ऋत्वातिदेशः क्रियते इति। तर्हि तत्र उच्यते भोः सम्यक् शङ्कितं भवता, परन्तु इत्यत आह किमाह
नाम सम्यक् शङ्कितं भवता, परन्तु न ह्ययम् अलविधिः। प्रकृते अल्विधिः नास्ति भोः। यद् भवान् कथयेत् यत् अल्विधौ स्थानिवद्भावो न भवति, अत्र अल्विधिः नास्ति। तदेव मूले उक्तं न हि अयम् अल्विधिः, नाम प्रकृते अल्विधिः नास्ति। प्रकृते भवान् चिन्तयन् अस्ति खलु यत् रेफस्य यकारः, नाम एकस्य अलः स्थाने यकारः इति, तथा न। कुतः इत्यतः आह, नाम कथं प्रकृते अल्विधिः नास्ति इति बोधनीयं खलु इत्यतः आह। किमाह पश्यन्तु। रोः इति समुदायरूपाश्रयणात् इति मूले उक्तं खलु, नाम रोः इति समुदायरूपाश्रयणात्। तत्र अस्य सामान्येन अर्थः उच्यते, नाम प्रकृते रेफस्य यत्त्वं भवतु इति नोक्तं केन, भोभगोगो अपूर्वस्य योषि इत्यनेन। तेन तु रोः यादेशः भवतु इत्युच्यते। नाम यस्य तत्र रोः सुपि इत्यस्मात् रोः इति खलु लब्धम्। एवं खलु, नाम यस्य स्थाने आदेशः विधातव्यः सः रेफः न उच्यते। सः तु अनुबन्धसहितः यः रु वर्तते तस्य अनुबन्धसहितस्य स्थाने यत्त्वं भवतु इत्युच्यते। केवलस्य रेफस्य स्थाने यत्त्वं भवतु इति नोच्यते। अनुबन्धसहितश्च समुदायः अस्ति। सः एकः वर्णः नास्ति, एकः अल् नास्ति। यद्यपि सत्यं तस्य ऋ इत्येव अवशिष्यते, व्यवहारकाले रोः ऋ इत्येव अवशिष्यते, तत्सर्वम् अङ्गीकुर्मः। अनुबन्धविनिर्मुक्तस्य एव च ग्रहणं भवति, सत्यम् अङ्गीकुर्मः। अनुबन्धात् विनिर्मुक्तः यः तस्य एव वयम् अवशिष्टस्य ग्रहणं कुर्मः, सत्यम् अङ्गीक्रियते। परन्तु तत्तु प्रयोगे, व्यवहारे। प्रकृते तु यत्त्वविधिः कस्य स्थाने कर्तव्यः, सः यत्त्वविधिः अथवा सः यत्त्वादेशः रेफस्य स्थाने कर्तव्यः इति नोक्तमेव। पश्यन्तु सूत्रार्थम्, एतत्पूर्वकस्य रोः यादेशः इत्युच्यते। तर्हि रुः तु समुदायः वर्तते, नाम वर्णसमुदायः सः वर्तते, एकः अल् नास्ति। सः ऋ अपि अस्ति, उ अपि अस्ति। अतः यद्यपि तस्मात् तस्य रेफः एव अवशिष्यते, परन्तु यत्त्वविध्यर्थं तु रोः स्थाने भवतु इत्युक्तं, न तु रेफस्य स्थाने भवतु इत्युक्तम्। रुः च समुदायः, वर्णसमुदायः, द्वयोः समुदायः सः वर्तते, वा न वा? अतः प्रकृते अल्विधिः नास्ति। तस्मात् भवान् न अल्विधौ इति, नाम अनल्विधौ इति निषेधः अत्र प्रवर्तते। अतः प्रकृते विसर्गे ऋत्वातिदेशः कर्तुं न शक्यते। अतः ऋत्वादिदेशाभावे प्रकृते प्राप्तस्य यत् नाम प्रकृते ऋत्वादिदेशाभावे यत्त्वस्य तत्र स्थानिवद्भावेन यत्त्वस्य प्राप्तिरपि न भवति, तस्य तद्वारणाय अशीतिग्रहणं कर्तव्यम् इत्यपि, अशीतिग्रहणं न कर्तव्यम् इति यद्भवता उच्यते पूर्वपक्षिणा, तथा नास्ति भोः। प्रकृते स्थानिवद्भावेन विसर्गे ऋत्वादिदेशः लभ्यते एव। अत्र अल्विधिः नास्ति, येन अल्विधौ स्थानिवद्भावः न इति निषेधः प्रवर्तेत। प्रकृते अनल्विधिरेव। कुतः? यतः रुः इति समुदायस्य स्थाने उक्तः वर्तते यादेशः, न तु केवलस्य रेफस्य स्थाने। अतः प्रकृते यत्त्वं प्राप्नोति एव, तद्वारणाय अशीतिग्रहणं कर्तव्यं। ततश्च परतः सकारः न लभ्यते। एवं खलु? परतः अश्वर्णः न लभ्यते, सकारः एव अस्ति। समीचीनम् इति समाधानं भवति। परन्तु व्याख्याता
प्रकृते यया विशिष्टया शैल्या कथयन् अस्ति तां शैलीम् अनुसरन्तः वयम् अग्रिमे पाठे अस्य विचारस्य तत्र उपसंहरणं करिष्यामः। अद्य तावत् एतावदेव पठित्वा अत्रैव अस्य पाठस्य उपसंहरणं वयं कुर्मः। समीचीनं। भवतु मङ्गलं। मुनित्रयं नमस्कृत्य तुदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। एवञ्च स्वादिसन्धिप्रकरणस्य अस्य चतुर्थः पाठः एषः अस्माकं क्रमे सम्पन्नतां गतः।